श्रीमन्नारायणीयम् ऐन्दावद् दशकं सान्त्रानन्दाराहम्। व्यक्ताव्यक्तमिदं न हिंचिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च ददामृतं च समभून् आग्नो न रात्रे स्थितिः तत्रैकस्त्वमशिक्ष्यता किल परानन्दप्रकाशात्मना कालकर्म गुणाश्च जीवनिवह विश्वं च कार्यं विभो चिल्लीलारतिमेयुषी त्वयि ददा निर्लीनता माययुः तेषां नैव वदन्त्यसद्वमयि भो शक्त्यात्मनाधिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवञ्च द्विपरार्थकालविगतौ ईक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि सुक्षुभे त्रिभुवने भावाय माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रिया माया सन्निहितोमब्रविष्टवपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिदात भवता संयोदिता च स्वयं माया सा खलु बुद्धिदत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सद्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमेद्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमाद्रिवितताम् आसाद्य वैकारिको भूयस्थैजसतामसा विधिभवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्क पाश्यश्विनो वग्निन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसभुक्यहङ्कृतिमिलच्चित्ताख्यवृद्ध्यन्वितं तच्चान्दःकरणं विभो तव बलात् सत्त्वांश एवासृजर्जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनी त्वद्बलात् शब्दात् व्योमददः ससर्जितविभो स्पर्शं दतो मारुतं तस्मात् रूपमतो महोत च सरम् तोयं च गन्तं महीम् एवं माधव पूर्वपूर्वकलनात् आद्यात्यधर्मान्वितं बोधग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् येथे बोधगणास्तदेन्द्रियगणा देवाश्च जाता पृथक् नोषे गुर्भुवनाण्ड निर्मितिविधौ देवैरमीभिस्तथा त्वं नानाविधशुक्तिभिर्नुदगुणस्तत्त्वान्यमुन्याविशन् श्रेष्ठाशक्तिमुदीर्यतानि कडयन् हैरण्यमण्डं यदाह अण्डं तत्खलु पूर्वसृष्टसलिले अधिष्ठत्सहस्रं समाह निर्बिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाग्वयम् साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मको निर्बाधोऽसि मरुत्पुरादिभसमां त्रायस्व सर्वामयात् श्रीहरे नमः।